श्री गुरुभ्यो नमः। ओम श्री गुरुभ्यो नमः। ओम श्री कृष्णाय परमात्मने नमः। ओम श्री कृष्णाय परमात्मने नमः। श्रीमद्भगवद्गीता श्रीमद्भगवद्गीता अथ तृतीयोऽध्यायः अथ तृतीयोऽध्यायः कर्मयोगः। कर्मयोगः। न कर्मणामनारम्भात् न कर्मणा न कर्मणा Manarambhat. Actually, we should not divide like this, but for your practice and all, making so that everyone easily can do it. okay. Na karmana manarambhat. न कर्मणा मनारम्भात् Very good. Na karmana manarambhat. न कर्मणा मनारम्भात् Na karmana manarambhat. Three न times. न कर्मणा मनारम्भात् न कर्मणा मनारम्भात् न कर्मणा मनारम्भात् नैष्कर्म्यं नैष्कर्म्यं पुरुषोऽश्नुते. पुरुषोऽश्नुते नैष्कर्म्यं नैष्कर्म्यं पुरुषोऽश्नुते. पुरुषोऽश्नुते नैष्कर्म्यं पुरुषोऽश्नुते. नैष्कर्म्यं पुरुषोऽश्नुते नैष्कर्म्यं पुरुषोऽश्नुते. Three times. नैष्कर्म्यं पुरुषोऽश्नुते नैष्कर्म्यं पुरुषोऽश्नुते नैष्कर्म्यं पुरुषोऽश्नुते. Others also please practice, no, in the mute only. Yes. Okay. Others, okay, please. न कर्मणामनारम्भात् नैष्कर्म्यं पुरुषोऽश्नुते. न कर्मणा मनारम्भात् नैष्कर्म्यं पुरुषोऽश्नुते न च संन्यस न च संन्यस न च संन्यसनादेव. न च संन्यसनादेव Three times. न च संन्यसनादेव न च संन्यसनादेव न च संन्यसनादेव न च संन्यसनादेव. न च संन्यसनादेव. That by means that abrupt stop also we can do. न च संन्यसनादेव. न च संन्यसनादेव सिद्धिं सिद्धिं समधि समधि गच्छति. गच्छति सिद्धिं समधि गच्छति. सिद्धिं समधि गच्छति सिद्धिं समधि गच्छति. सिद्धिं समधि गच्छति Three times. सिद्धिं समधि गच्छति सिद्धिं समधि गच्छति सिद्धिं समधि गच्छति. न च संन्यसनादेव सिद्धिं समधि गच्छति. न च संन्यसनादेव सिद्धिं समधि गच्छति. Three times. न च संन्यसनादेव सिद्धिं समधि गच्छति न च संन्यसनादेव सिद्धिं समधि गच्छति न च संन्यसनादेव सिद्धिं समधि गच्छति. न कर्मणामनारम्भात् नैष्कर्म्यं पुरुषोऽश्नुते. न च संन्यसनादेव सिद्धिं समधि गच्छति. न कर्म Ma'am, can you tell it again? न कर्मणामनारम्भात् न कर्मणामनारम्भात् नैष्कर्म्यं पुरुषोऽश्नुते
न च सन्न्यसनादेव सिद्धिं समधिगच्छति. Very good. Okay, can you tell 3 times? Are you Yes, able to yes. see the screen? Yes, ma'am. Okay. न कर्मणा मनारम्भात् नैष्कर्म्यं पुरुषोऽश्नुते न च सन्न्यसनादेव सिद्धिं समधिगच्छति. न कर्मणा मनारम्भात् नैष्कर्म्यं पुरुषोऽश्नुते न च सन्न्यसनादेव सिद्धिं समधिगच्छति. न कर्मणा मनारम्भात् नैष्कर्म्यं पुरुषोऽश्नुते न च सन्न्यसनादेव सिद्धिं समधिगच्छति. Very good. Hari Om Tat Sat. Okay, now